બધું છે. બોલો શાંતિનાથ ભગવાન કી જય, પાર્શ્વનાથ ભગવાન કી જય. નમો અર્યંતાણમ, નમો સિદ્ધાણમ, નમો આર્યાણમ, નમો વજ્જાયાણમ, નમો લોયે સૌવસાઓણમ. ઓમ નમ સિદ્ધેભ્ય, ઓમ નમ સિદ્ધેભ્ય, ઓમ નમ સિદ્ધેભ્ય. શ્રી વીતરાગાય નમઃ. ઓમ નમો અરહતે ભગવતે શ્રીમતે શ્રી પાર્થતીર્થંકરાય દ્વાદશગણ શુક્લ ધ્યાન પવિત્રાય સર્વજ્ઞાય સ્વયંવય સિદ્ધાય બુદ્ધાય પરમાત્મને પરમ સુખાય त्रैलोक्यव्याप्ताय अनंत संसार चक्रविरदनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत वीर्याय अनंत सुखाय सिद्धाय बुद्धाय त्रैलोक्यशंकराय सत्यज्ञानाय सत्यभवने धरिणभनामण्डलमण्डिताय ऋष्यारिका श्रावक श्राविका प्रमुचतुर्विनाशनाय घातिविनाशनाय अघातिविनाशनाय अपायमस्माकं चिन्दिर मृत्यु अतिकामां परतिकामां क्रोधं अग्निं सर्वशत्रुभावं सर्वोपसर्गं सर्वविघ्नं सर्वभयं सर्वराजभयं सर्वचौरभयं सर्वदुष्टभयं सर्वमृगभयं सर्वमात्मकभयं सर्वपरमन्त्रं सर्वशूलरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वक्रूररोगं सर्वनरमारे सर्वगजमारे सर्व अश्वमारे सर्वगोमारे सर्वमहिषमारे सर्वधान्यमारे सर्ववृक्षमारे सर्वगलमारे सर्वपत्रमारे सर्वपुष्पमारे सर्वफलमारे सर्वराष्ट्रमारे सर्वदेशमारे सर्वविषमारे सर्वेतालशाग्निभयं सर्ववेदनीयं सर्वमोहनीयं सर्वकर्माष्टकं. ओम सुदर्शन महाराज चक्र विक्रम तेजो बल शौर्य वीर शांती सर्वजनानंदनम सर्वभव्यानंदनम सर्वगोकुलानंदनम सर्वग्राम नगर खेट कर्ट मटम पतन द्रोणमुख सौवानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजमानंदनम श्री कुलम कुलचाराम से स्थापित बद्रीनाथ अहिंसा संस्कार पदयात्रा भारत गौरव साधना महोदय आचार्य श्री 108 प्रसन्न सागरजी महाराज एवं सौम्यमूर्ति श्री 108 पीयूष सागरजी महाराज ससंग पदविहार निर्विघ्न संपन्न हेतु शांतिधारा करता परिवार श्रीमान कन्हैयालालजी, धनराजजी, शांतीलालजी, कांतीलालजी, मांतीलालजी, प्रकाशजी, पदमजी, प्रवीणजी, समस्त झांझरी परिवार, हैदराबाद, अमेरिका. श्रीमान राजेश जी पहाड़े, इनके शीघ्र स्वास्थ्य लाभ हेतु सकल दिगंबर जैन समाज हैदराबाद, सिकंदराबाद, नमोकार महिला मंडल हैदराबाद, समस्त कुलचाराम मंदिर ट्रस्ट कमिटी सर्व दुःख हनान the the पच पच कुट कुट शीघ्रं शीघ्रं यस्तुकं त्रिषु लोकेषु व्याधि व्यसनवर्जितम् अवैषयमारोग्यं शस्त्रस्तु विधीयते. ओम शिवमस्तु, शांतिरस्तु, तुष्टिरस्तु, स्वस्तिरस्तु. कुलगोत्रं धनं धान्यं पद्मप्रभचंद्रप्रभु वासुपूज्य मल्लिवर्मा पुष्पदंत शीतल मुनिसूर्य नेमिनाथ पाशन इत्यभ्यो नमः. इत्यनेन मन्त्रेण नववर्षान्तर्गत धारावर्षणम्. ओम ह्रीं श्रीमन्तं भगवन्तं कृपालसन्तं श्री ऋषभादि महावीरपर्यन्त चतुर्विंशति तीर्थंकर परमदेव आद्यनावाद्य जम्बूद्वीपे भरतक्षेत्रे आर्यखण्डे भारतदेशे तेलङ्गाना प्रान्ते कुलाचारं नगरे शुद्धं स्थितिः वैशाखशुद्धि षष्ठी वा शनिवासरे मुन्यारेका श्रावक श्राविकानां सकल वंशराज जलधाराधरी आरोग्य करोमि स्वाहा. ओम ह्रीं श्री शांतिनाथाय जगत सर्वपद्रव शांतिं कुरु कुरु ह्रीं नमः. ओम ह्रीं श्री शांतिनाथाय जगत शांतिकराय सर्वपद्रव शांतिं कुरु कुरु स्वाहा. ओम ह्रीं श्री शांतिनाथाय जगत शांतिकराय सर्वपद्रव शांतिं कुरु कुरु स्वाहा. सम्पूजकानां प्रतिपालकानां एतीन्द्र सामान्यतपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञां करोतु शान्तिं भगवान् जिनेन्द्र, करोतु शान्तिं भगवान् जिनेन्द्र, करोतु शान्तिं भगवान् जिनेन्द्र. मम हृदय के बगिया में तव गुण की बहार आई. कर्मों की सेना भी पूजन से भग जाए। अनर्घ्य पद देना, मिल जाए मुझे मुक्ति। कुलचा राम के पारसनाथ, हमें दो ऐसी शक्ति, हम पारस बन जाए। करु तव पद की भक्ति। ओम ह्रीं श्री कुलचाराम के पारसनाथ जिनेन्द्राय शांतिधारा अभिषेकाय अर्घ्यं निर्वपामिति स्वाहा। नमोस्तु भगवन्।